जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त
कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत्
धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया यत् त्सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि। तेजो वारिमिदां विनिमया
यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृष्टा भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं धीमहि। जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादि कवे मुह्यन्ति यत् सूर्यायपि
तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि तेजो वारिमिदां विनिमया यत्त्रिसर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि जन्माद्यस्य यतः अन्वयादितिरता अर्थस्य विज्ञासुराट् प्रभु तेने ब्रह्महृदादिकवे मुह्यन्ति यत् सूर्यापि
तेजो वारिनिदां विनिमया यत् सर्गा अमृता भवेत् धाम्ना स्वेन सदा निरस्त कुहुकं सत्यं परं